शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परस्यतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं తమాశ్రయే. శ్రీ గురుభ్యో నమః. ఇప్పటి వరకు మనం శ్రీ విష్ణు సహస్రనామ స్తోత్రంలో 50 శ్లోకాలు నేర్చుకుని ఉన్నాం. ఈరోజు 51వ శ్లోకం నుండి 55వ శ్లోకం వరకు నేర్చుకుందాం. 51వ శ్లోకం. ధర్మగు ధర్మగు ధర్మకృద్ధర్మి ధర్మకృద్ధర్మి సదసత్ సదసత్ క్షరమక్షరం క్షరమక్షరం అవిజ్ఞాత అవిజ్ఞాత సహస్రాంశుర్ సహస్రాంశుర్ విధాత విధాత కృతలక్షణః కృతలక్షణః. ధర్మగు ధర్మగు ధర్మకృద్ధర్మి ధర్మకృద్ధర్మి సదసత్ సదసత్ క్షరమక్షరం క్షరమక్షరం అవిజ్ఞాత అవిజ్ఞాత సహస్రాంశుర్ సహస్రాంశుర్ విధాత విధాత కృతలక్షణః కృతలక్షణః. ధర్మగుబ్ధర్మకృద్ధర్మి ధర్మగుబ్ధర్మకృద్ధర్మి సదసక్షరమక్షరం సదసక్షరమక్షరం అవిజ్ఞాత సహస్రాంశుర్ అవిజ్ఞాత సహస్రాంశుర్ విధాత కృతలక్షణః విధాత కృతలక్షణః. ధర్మగుబ్ధర్మకృద్ధర్మి ధర్మగుబ్ధర్మకృద్ధర్మి సదసక్షరమక్షరం సదసక్షరమక్షరం అవిజ్ఞాత సహస్రాంశుర్ అవిజ్ఞాత సహస్రాంశుర్ విధాత కృతలక్షణః విధాత కృతలక్షణః. ధర్మగుబ్ధర్మకృద్ధర్మి సదసక్షరమక్షరం ధర్మగుబ్ధర్మకృద్ధర్మి సదసక్షరమక్షరం అవిజ్ఞాత సహస్రాంశుర్విధాత కృతలక్షణః అవిజ్ఞాత సహస్రాంశుర్విధాత కృతలక్షణః. ధర్మగుబ్ధర్మకృద్ధర్మి సదసక్షరమక్షరం ధర్మగుబ్ధర్మకృద్ధర్మి సదసక్షరమక్షరం అవిజ్ఞాత సహస్రాంశుర్విధాత కృతలక్షణః అవిజ్ఞాత సహస్రాంశుర్విధాత కృతలక్షణః. 52వ శ్లోకం. గభస్తినేమి గభస్తినేమి సత్వస్థ సత్వస్థ సింహో సింహో భూత భూత మహేశ్వరః మహేశ్వరః. గభస్తినేమి గభస్తినేమి సత్వస్థ సత్వస్థ సింహో సింహో భూత భూత మహేశ్వరః మహేశ్వరః. ఆదిదేవో ఆదిదేవో మహాదేవో మహాదేవో దేవేశో దేవేశో దేవభృద్గురుః దేవభృద్గురుః. గభస్తినేమి గభస్తినేమి సత్వస్థ సత్వస్థ సింహో సింహో భూత భూత మహేశ్వరః మహేశ్వరః. ఆదిదేవో ఆదిదేవో మహాదేవో మహాదేవో దేవేశో దేవేశో దేవభృద్గురుః దేవభృద్గురుః. గభస్తినేమి సత్వస్థ గభస్తినేమి సత్వస్థ సింహో భూతమహేశ్వరः సింహో భూతమహేశ్వరः. ఆదిదేవో మహాదేవో ఆదిదేవో మహాదేవో. देवेशो देवभृद्गुरुः। देवेशो देवभृद्गुरुः। गभस्तिनेमि सत्त्वस्तः। गभस्तिनेमि सत्त्वस्तः। सिंहो भूतमहेश्वरः। सिंहो भूतमहेश्वरः। आदिदेवो महादेवो। आदिदेवो महादेवो। देवेशो देवभृद्गुरुः। देवेशो देवभृद्गुरुः। गभस्तिनेमि सत्त्वस्तः। गभस्तिनेमि सत्त्वस्तः। सिंहो भूतमहेश्वरः। सिंहो भूतमहेश्वरः। आदिदेवो महादेवो। आदिदेवो महादेवो। देवेशो देवभृद्गुरुः। देवेशो देवभृद्गुरुः। गभस्तिनेमिः सत्त्वस्तः। गभस्तिनेमिः सत्त्वस्तः। सिंहो भूतमहेश्वरः। सिंहो भूतमहेश्वरः। आदिदेवो महादेवो। आदिदेवो महादेवो। देवेशो देवभृद्गुरुः। देवेशो देवभृद्गुरुः। गभस्तिनेमि सत्त्वस्तः। गभस्तिनेमि सत्त्वस्तः। सिंहो भूतमहेश्वरः। सिंहो भूतमहेश्वरः। आदिदेवो महादेवो। आदिदेवो महादेवो। देवेशो देवभृद्गुरुः। देवेशो देवभृद्गुरुः। गभस्तिनेमि सत्त्वस्तः। सिंहो भूतमहेश्वरः। गभस्तिनेमि सत्त्वस्तः। सिंहो भूतमहेश्वरः। आदिदेवो महादेवो। देवेशो देवभृद्गुरुः। आदिदेवो महादेवो। देवेशो देवभृद्गुरुः। गभस्तिनेमि सत्त्वस्तः। सिंहो भूतमहेश्वरः। गभस्तिनेमि सत्त्वस्तः। सिंहो भूतमहेश्वरः। आदिदेवो महादेवो। देवेशो देवभृद्गुरुः। आदिदेवो महादेवो। देवेशो देवभृद्गुरुः। 53వ శ్లోకం. उत्तरो उत्तरो गोपतिर् गोपतिर् गोप्ता गोप्ता ज्ञानगम्यः ज्ञानगम्यः पुरातनः पुरातनः शरीर शरीरभूत भूत भृद् भोक्ता भोक्ता कपीन्द्रो कपीन्द्रो भूरिदक्षिणः भूरिदक्षिणः उत्तरो उत्तरो गोपतिर्गोप्ता गोपतिर्गोप्ता ज्ञानगम्यः ज्ञानगम्यः पुरातनः पुरातनः शरीर शरीर भूत भूत भृद् भृद् भोक्ता भोक्ता कपीन्द्रो कपीन्द्रो भूरिदक्षिणः भूरिदक्षिणः उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः कपीन्द्रो भूरिदक्षिणः उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता। शरीरभूतभृद्भोक्ता। कपीन्द्रो भूरिदक्षिणः। कपीन्द्रो भूरिदक्षिणः। शरीरभूतभृद्भोक्ता। शरीरभूतभृद्भोक्ता। कपीन्द्रो भूरिदक्षिणः। कपीन्द्रो भूरिदक्षिणः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। 54వ శ్లోకం. సోమపో। సోమపో। అమృతపస్సోమ। అమృతపస్సోమ। పురుజిత్పురు। పురుజిత్పురు। సత్తమః। సత్తమః। వినయో। వినయో। జయ। జయ। సత్యసంధో। సత్యసంధో। దాసార్హ। దాసార్హ। సాత్వతాం పతిః। సాత్వతాం పతిః। సోమపో। సోమపో। అమృతపస్సోమ। అమృతపస్సోమ। పురుజిత్। పురుజిత్। పురుసత్తమః। పురుసత్తమః। వినయో। వినయో। జయ। జయ। సత్యసంధో। సత్యసంధో। దాసార్హ। దాసార్హ। సాత్వతాం పతిః। సాత్వతాం పతిః। సోమపోమృతపస్సోమః। సోమపోమృతపస్సోమః। పురుజిత్ పురుసత్తమః। పురుజిత్ పురుసత్తమః। వినయో జయः సత్యసంధో। వినయో జయः సత్యసంధో। దాసార్హः సాత్వతాం పతిః। దాసార్హः సాత్వతాం పతిః। దాసార్హः సాత్వతాం పతిః। దాసార్హः సాత్వతాం పతిః। సోమపోమృతపస్సోమ। సోమపోమృతపస్సోమ। పురుజిత్ పురుసత్తమః। పురుజిత్ పురుసత్తమః। వినయో జయः సత్యసంధో। వినయో జయः సత్యసంధో। దాసార్హः సాత్వతాం పతిః। దాసార్హः సాత్వతాం పతిః। సోమపోమృతపస్సోమః పురుజిత్ పురుసత్తమః। సోమపోమృతపస్సోమః పురుజిత్ పురుసత్తమః। వినయో జయः సత్యసంధో దాసార్హः సాత్వతాం పతిః। వినయో జయः సత్యసంధో దాసార్హः సాత్వతాం పతిః। సోమపోమృతపస్సోమః పురుజిత్ పురుసత్తమః। సోమపోమృతపస్సోమః పురుజిత్ పురుసత్తమః। వినయో జయः సత్యసంధో దాసార్హः సాత్వతాం పతిః। వినయో జయः సత్యసంధో దాసార్హः సాత్వతాం పతిః. 55వ శ్లోకం. జీవో. జీవో. వినయిత. వినయిత. సాక్షి. సాక్షి. ముకుందో. ముకుందో. అమిత విక్రమః. అమిత విక్రమః. అంభో. అంభో. निधिरनन्तात्मा। निधिरनन्तात्मा। महो। महो। दधिशयोऽन्तकः। दधिशयोऽन्तकः। जीवो। जीवो। विनयिता। विनयिता। साक्षी। साक्षी। मुकुन्दो। मुकुन्दो। अमितविक्रमः। अमितविक्रमः। अम्भोनिधिः। अम्भोनिधिः। अनन्तात्मा। अनन्तात्मा। महो। महो। दधिशयोऽन्तकः। दधिशयोऽन्तकः। अम्भो। अम्भो। निधिरनन्तात्मा। निधिरनन्तात्मा। महो। महो। दधिशयोऽन्तकः। दधिशयोऽन्तकः। जीवो विनयिता साक्षी। जीवो विनयिता साक्षी। मुकुन्दोऽमितविक्रमः। मुकुन्दोऽमितविक्रमः। अम्भोनिधिरनन्तात्मा। अम्भोनिधिरनन्तात्मा। महोदधिशयोऽन्तकः। महोदधिशयोऽन्तकः। जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः। जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः। अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः। अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः। जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः। जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः। अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः। अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः। 51వ శ్లోకం నుండి 55వ శ్లోకం వరకు ఒకసారి వరుసగా. ధర్మగుబ్ధర్మకృద్ధర్మీ సదసక్షరమక్షరం అవిజ్ఞాతా సహస్రాంశుర్ విధాతాకృతలక్షణః గభస్తినేమి సత్వస్థః సింహో భూతమహేశ్వరః ఆదిదేవో మహాదేవో దేవేశో దేవభృద్గురుః उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित्पुरुसत्तमः विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरనంతాత్మా మహోదధిశయోంతకః. ఈరోజు 51వ శ్లోకం నుండి 55వ శ్లోకం వరకు నేర్చుకోవడం జరిగింది. రేపు 56వ శ్లోకం నుండి 60వ శ్లోకం వరకు నేర్చుకుందాం. వాసుదేవ.